भगवद्गीता ध्यानम् ऐश्वर्यदा भगवद्गीता ज्ञानमार्गदा सन्तोषदा अभयधैर्यसंयोगदा स्मरणे जयम् सर्वदा हस्तदीपः अथ चिन्ता अर्जुन उवाच न काङ्क्षे विजयम् कृष्ण न च राज्यम् सुखानि च किन्नो राजेन गोविन्द किम् भोगैर्जीवितेन वा श्रीभगवानुवाच कुतस्त्वा कष्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैव्यम् मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रम् हृदयदौर्बल्यम् त्यक्तो तिष्ठपरन्तप इति चिन्ता अथोपायः अर्जुन उवाच न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धम् राज्यम् सुराणामपि चाधिपत्यम् कार्पण्यदोषोपगतः स्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छेयस्यान्निश्चितम् ब्रूहितन्मे शिष्यस्तेहं शाधिमाम् त्वाम् प्रपन्नम् श्रीभगवान् मय्या समनः पार्थ योगम् युञ्जन् मदाश्रयः असंक्षयम् समग्रम् माम् यथा ज्ञास्यसि तच्छृणु इत्युपायः अथ स्तुतिः मनुष्याणाम् सहस्रेषु यतति सिद्धये यततामपि सिद्धानाम् कश्चिन् माम् वेत्ति तत्त्वतः ज्ञानम् तेऽहम् स विज्ञानम् इदम् वक्ष्याम् यशेषतः यज्ञात्वा मेघभूयोऽन्यत् ज्ञातव्यमवशिष्यते इति स्तुतिः अथ प्रकृती भूमिरापो नलो वायुः खम् मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्याम् प्रकृतिम् विद्धि मे पराम् जीवभूताम् महाबाहो ययेदम् धार्यते जगत् एतद् योनीनि भूतानि सर्वाणीत्युपधारय अहम् कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा इति प्रकृती अथ धारणा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणाइव यथा यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्तानीत्युपधारय इति धारणा अथ सृष्टिः सर्वभूतानि कौन्तेय प्रकृतिम् यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिम् स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमम् कृत्स्नम् अवशम् प्रकृतिर्वशात् न च माम् तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तम् तेषु कर्मसु इति सृष्टिः अथ यात्रा त्रैविद्या माम् सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिम् प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तम् भुक्त्वा स्वर्गलोकम् विशालम् क्षीणे पुण्ये मर्त्यलोकम् विशन्ति एवम् धर्ममनुप्रपन्नाः गतागतम् कामकामा लभन्ते इति यात्रा अथ मुक्तिः इदम् ज्ञानमुपाश्रित्य मम साधरं यमागताः सर्गेऽपि प्रलयेन व्यथन्ति च यतः प्रवृत्तिर्भूतानाम् येन सर्वमिदम् ततम् स्वकर्मणा तमभ्यर्च्य सिद्धिम् विन्दति मानवः इति मुक्तिः अथ स्वाध्यायः अध्येष्यते च ययिमम् धर्म्यम् संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः लोकान् प्राप्नुयात् पुण्यकर्मणाम् इति स्वाध्यायः अथ प्रवचनम् इदम् ते न तपस्काय भक्ताय कदाचन न च शुश्रूषवे वाच्यम् न च माम् योऽभ्यसूयति यैमम् परमम् गुह्यम् मद्भक्तेष्वभिधास्यति भक्तिम् मयि पराम् कृत्वा मामेवैश्यत्यसंशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्माद् अन्यः प्रियतरो भुवि इति प्रवचनम् अथ समापनम् श्रीभगवानुवाच कच्चिदेतच्छ्रुतम् पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनम् तव इति समापनम् अथ लाभः सञ्जय उवाच यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवाणीतिर्मतिर्मम इति लाभः ओम् तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे हस्तदीपः आदौ चिन्तोपायस्तुतिः मध्ये प्रकृतिधारणा सृष्टिर्यात्रामुक्तिस्तथा अन्ते स्वाध्यायः प्रवचनम् समापणम् लाभो हस्तदीपे सङ्घनीकृतप्रकाशाः सुमनः सुबोधोद्घाटकाः अपि सर्वशास्त्रद्वारकाः ऐश्वर्यदा भगवद्गीता ज्ञानमार्गदा सन्तोषदा अभयधैर्यसंयोगदा स्मरणे जयं सर्वदा स्मरणे जयं सर्वदा